कार्पण्यदोषोपहतस्वभावः पृच्छावित्वान् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहितं मे शष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् दोषो पहत स्वभाव का दीर्घ का श्लोक प्रारंभ आगता है कापण्य रीति बेड़ का चेना दीर्घ बरली मुे प मेले आघात कार्पण्य दोषो पहत स्वभाव पहतस्व तमेले तो आघात भाव पृछा पृछा मी मी रस्व अदर मेले आघात पृछा धर्म संमू धर्म संमू संूढ़ीर्घ मुंदेढ़ महाप्राण ह्रस्व चेता धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे यच्छ्रेयस् इलि यच्छ्रे यनन्तर अर्धच इदे मुन्दे छ्रे इदे यच्छ्रेयस् विसर्गद उच्चारणे अर्धसर् इति यच्छ्रे यस्यान्निश्चितम् स्यान्निश्चितम् डबल् न केना गे यच्छ्रे यस्यान्निश्चितम् ब्रूहि तन्मे ब्रूहि ब्रूदीर्घ हीरस्व मुन्दे तन्मे त मेले आघात मे दीर्घ ब्रूहि तन्मे शिष्यस्तेहम् मोद्लु तालव्य श इकारद रस्व अदरनन्तर मूधन्य श यकारद संयुक्ताक्षर बे श्यस्तेऽहं शाधि शादीर्घधिमहाप्राणरस्व शाधि मान्त्वां प्रपन्नम् नोडोण पूर्ति श्लोक तार्पण्यदोषोपहतस् स्वभावः पृच्छामि त्वान् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितम् ब्रोहितन्मे शिष्यस्तेऽहम् शाधिमान् त्वाम् प्रपन्नम् नहि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धम् राज्यम् सुराणामपि चाधिपत्यम् नहि प्रपश्यामि ममापनुद्यात् नहि ನ ಹಿ ಎರಡು ರಸ್ವ ಹಿ ಮೇಲೆ ಸುಂದರವಾದ ಆಘಾತ ಪದ್ದು ಮುಂದೆ ಪ್ರ ಸಂಯಸ್ ಅಕ್ಷರ ಬಂದ ಕಾರಣ ನಹಿ ಪ್ರಪಶ್ಯ ಪ್ರಪಶ್ಯ ಅರ್ಧಶ ಪೂರ್ತಿ ಯಾ ಇದೆ ಪ್ರಪಶ್ಯಾಮ ಮಾಪನುದ್ಯಾ ನಹೆ ಪ್ರಪಶ್ಯಾಮ ನು ಮೇಲೆ ಆಘಾತ ಚರಣ ಕೊನೆಗೊಳ್ತಾ ಇದೆ ಅರ್ಧ ಕಾರದ ಮೇಲೆ नहि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणा यच्छोक य मेले सुन्दरवादाघात यच्छोक मुच्छो मुमेले आघात क्षण मूर्धन्यष मुन्देण एरडुनु ह्रस्व याणा याणादीर्घ यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत् अवाप्य वा दीर्घ आघात मन्दे अर्धप पूर्तिय संयुक्ताक्षर अवाप्य भूमा ए दीर्घ भूमहाप्राणदीर्घ भूमा वसपत् वृद्धम् पत्नन्तर अर्धतः पूर्ति न इदे पत्न मृ मेले आघात अवाप्य भूमावस पत्न वृद्धम् राज्यम् रादीर्घनन्तर आघात राज्यम् सुराणामपि चाधिपत्यम् राज्यम् सुराणा राणा एरडु दीर्घ मपि चाधिपत्यम् पमिले आघात नोडोणा पूर्तिश्लोक न हि प्रपश्यामि ममापनुद्याद्यच्छोकमुच्छोषणमिन्द्रियाणा अवाप्यभू ृद्धं राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषि केशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः श्लोककु मु सञ्जय उवाच एवमुक्त्वा केशम् एवमुक्त्वा मूनन्तर अर्धक अर्धत पूर्ति वा मू व्यञ्जनगि कूडिद संयुक्ताक्षर एवमुक्त्वा मुक्त्वार्षी केशं गुडाकेशः ಪರಂತಪ ನಯೋತ್ಸ್ಯ ಇತಿ ಇಂದ ನಯೋತ್ಸ್ಯ ಇಲ್ಲಿ ನಯೋತ್ಸ್ಯ ನ ಈ ರೀತಿ ನಾನ ದೀರ್ಘ ಮಾಡಬಾರ್ದು ನ ಆದ ನಂತರ ಮುಂದಿನ ಶಬ್ದ ಅದಕ್ಕೆ ಜೋಡಿಸಿ ನಯೋತ್ಸ್ಯ ನಯೋತ್ಸ್ಯ ಯೋ ನಂತರ ಅರ್ಧತ ಅರ್ಧಸ ಪೂರ್ತೀಯ ನಯೋತ್ಸ್ಯ ಇತಿ ಗೋವಿಂದಂ उक्तवा तुष्णीं बभूवः उक्तवा उक्तवा तुष्णीं तुष्णीं 2 दीर्घ बभूवः ನೋಡಣಾ ಪೂರ್ತಿ ಶ್ಲೋಕ ಮೂಲ ಗೀತೆಯ ಪ್ರಕಾರ ಸಂಜಯ ಉವಾಚ ಏವಮುಕ್त्वा ಋಷೀಕೇಶಂ ಗುಡಾಕೇಶ ಫರಂತಪ न योत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः